Today, we are going to do the Narasimha Kavacha. Narasimha Kavacha is a very powerful mantra from Brahman Puran. Narasimha Kavacha was formerly spoken by Prahlad Maharaj. It protects us from all the evils. Chanting this mantra protects us and elevates us to heavenly planets. We now begin with the Narasimha Kavacha. क्षे प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसंपत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्मानर्थिंगं देवेशं हेमसिंहासनस्थितम् विर्वतासं प्रणयनं शरद् इन्दुसमप्रभं लक्ष्मीलिङ्गितवामाङ्गं विभूत्रिभिः उपाश्रितम् चतुर्भुजं कोमलांगं स्वर्णकुंडलशोभितं श्रियासुशोभितो रसकं सुरत्नकेयूरमुद्रितं तप्तकांचनसंकाशं पीतनिर्मलवाससं इंद्राजिस्वरमालिष्टस्फुरन्माणिक्यदीक्षिभिः विराजितपदद्वंद्वं शंखचक्रादिभिः स्वरितकमलासं वासं कृत्वा तु कवचं पठेत् नरसिंहो मे शिरौ पातु लोकरक्षात्मसंभवः सर्वगोपीस्तम्भवासफालं मे रक्षतो ध्वनिं नरसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतं मे पातु नरहरिः मुनिवर्यस्तुतिप्रियः नासामि सिंहनाशस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्यादिपः पातु नरसिंहो रसना मम वक्रं पातु इन्दुवदनः सदा प्रह्लादवन्दितः सिंह पातु मे कण्ठं स्कन्दभूभुरनान्तकृत् दिव्याश्रयशोभितो भुजौ नृसिंह पातु मे भुजौ करौ मे देववरदौ नृसिंह पातु सर्वतः हृदयं योधि सद्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्यक्ष वक्षःकुक्षिविदारणः नाभि मे पादनिर्हरस्वनाभिर्ब्रह्म संसतः ब्रह्माण्डकोटयः कट्या यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यं रूपधृक् ऊरु मनोभव पातु जननी नररूपधृक् चंगे पातु धराभार हर्ता यो सौंद्र केशरी सुधराज प्रतः पातु पादौ मे नरहरीश्वरः सहस्र शिरसा पुरुषा पातु मे सर्वशास्त्रनु महोग्रः पूर्वतः पातु महावीराग्रजोऽग्नितः महाविष्णु दक्षिणेतु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेषु दिशे मे सर्वतोमुखः नरसिंहं पातु वायव्यां सौम्यां भीषणविग्रहः ईशानां पातु भद्रो मे सर्वमङ्गलदायकः संसारभारं पातु नित्योर्नित्यर्न केसरी इदं नरसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमानं पठे नित्यं सर्वपापे प्रमुच्यते धनवाल्लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोति संशयं सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्षदेव्यानां ग्रहाणां विनिवारणं वृश्चिकोलसम्भूतविशापरनम्बरं ब्रह्मराक्षसीयक्षाणां दूरोच्चारणकारणम् भूर्जेव तालपत्रेव कवचं लिखितं शुभं करमूले धृतं येन सिद्धेयुः कर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वं एव जयं लभे एकसंज्ञं त्रिसंज्ञं वा यः पतिर्नीयतो नर
सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति द्वात्रिंशत्सहस्राणि पठेत् उदात्मभिर्नभिः कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम् तिलकं विप्रयाग्यस्तु तस्य गृहमयं हरेत् त्रिवारं जपमानस्तु दत्तं भार्याभिमन्त्र्य च प्राशयेद्यं नरं मन्त्रं नृसिंहध्यानमाचरेत् तस्य रोगा प्रणश्यन्ति ये च सुखदुःखसम्भवः किमत्र भवनोक्तेन नृसिंहः सदृशो भवेत् मनसा चिन्तितं यत्तु सतच्छाप्नोत्य संशयम् गर्जन्तं गर्जयन्तं निजभुजहटलं स्फोटयन्तं मतन्तं दीप्यन्तं तापयन्तं दिविभुविदितुचं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं विक्षन्तं घूणयन्तं करणिकरसताय दिव्यसिंहं नमामि इति श्रीब्रह्माण्डपुराणे प्रह्लादोक्तं श्रीनरसिंह कवचं सम्पूर्णम् Lord Narasimha is विघ्नविनाशक Chanting of Narasimha Kavacham sincerely will destroy all problems coming to us and our family. I hope you like hearing Narasimha Kavacham. This was brought to you by children of ICVK Mumbai. At ICVK Mumbai, we learn Bhagavad Gita shlokas, many mantras and stories from our Vedic scriptures. If you like it, please share it. Hare Krishna!